ते श्रीनृसिंहकवचम् इन्द्रादिदेवा वृन्देश तातेश्वरो जगत्पते महाविष्णुर्नृसिंहस्वाकवचं ब्रूहि मे प्रभो यस्या प्रपठनाद् त्रैलोक्यं विजयी भवेत्। श्रीब्रह्मोवाचः श्रीणु नारद वक्ष्यामि पुत्रा सृष्टो तपोधनः कवचं नरसिंहस्वा त्रैलोक्यविजयाभिधम् यस्या प्रपठनाद्यग्नि त्रैलोक्यविजयी भवेत्। षष्ठाहं जगतं वत्स पाठनधारणाद यतः लक्ष्मीर्जगत्त्रयापति संहत्या च महेश्वरः पाठनधारणाद्देवा बुभुवुषादिगीश्वराः ब्रह्मा मन्त्रमयं वक्षे भूतादिविनिवारकं यस्य प्रसाददुर्व्यासास्त्रैलोक्यविजयी मुनिः पाठनधारणाद्यस्य शान्त्या च क्रोधो भैरवः त्रैलोक्यविजयास्य कवचस्य प्रजापतिः ऋषीणान्दस्य गायत्री नृसिंहो देवता विभुः क्षुङ्बीजं मे शिरः पातु चन्द्रवर्णः महामनु उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं दात्रे साक्षादक्षो मन्त्रराज सुरुद्रमः कण्ठं पातु ध्रुवं क्षौं हृद्भागवते चक्षुषे मम नरसिंहाय च ज्वालामालिने पातु मस्तकं दीप्ताद्रष्टाय च तथा अग्निनेत्राय च नासिकां सर्वरोक्षाज्ञाय सर्वभूतविनाशाय च सर्वज्ञविनाशाय दह पचद्वयम् रक्ष सर्वमन्त्र स्वाहा पातु मुखं मम तरादि रामचन्द्राय नमः पयाददुग्नं मम क्लीं पायत् पाणिजुग्नं च तारं नमः पदं ततः नारायणाय पार्श्वश्च अं ह्रीं ख्रौं च हुं फट् षडाक्षरा कटिं पातु ॐ नमो भगवते पदं वासुदेवाय च पृष्ठं क्लीं कृष्णाय उरुदयं क्लीं कृष्णाय सदा पातु जानुनी च मुत्तमं क्लीं गुं क्लीं श्यामलाङ्गाय नमः पायात् पदद्वयं क्षौं नरसिंहाय रुं च सर्वाङ्ग्यं मे सदावतुः इति ते कथितं वत्स सर्वमन्त्रघविभग्रहं तव स्नेहान्मायाख्यातं प्रवक्तव्यं न कस्यचित् गुरुपूजं विधायाथ गृह्णीयात् कवचं ततः सर्वपुण्ययुतो भूत्या सर्वसिद्धियुतो भवेत्। शतमष्टोत्तरं चैव पुरस्सर्यविधिः स्मृतः हवनादीनदंशासेन विद्यासाधकसत्तमम् ततस्तु सिद्ध्यकवचः पुण्यात्मा मदनोपमः स्पर्धामुद्धया भवने लक्ष्मीवाणी वसे ततः कुञ्जायल्याष्टकं धृत्या मूलेनैव पठेत् सकृत् अपि वर्षसहस्राणां पूजाय फलमाप्नुयात् भुजे विलिख्यागुटिकं स्वर्णं स्थं धारयेद् यदि कण्ठे वा दक्षिणे बाहो नरसिंहो भवेत् स्वयं जुषीदा वामभुजे चैव पुरुषो दक्षिणे करहे बिभ्रीयात् कवचं पुण्यं सर्वसिद्धियुतो भवेत्। काकबन्धा च या नारी मृतवत्सा च या भवेत् जन्मबन्ध्या नष्टपुत्रा बहुपुत्रावती भवेत्। कवचस्य प्रसादेन जीवन्मुक्तो भवेन्नरः त्रैलोक्यं शोभयातेव त्रैलोक्यविजयी भवेत्। भूतप्रेतपिशाचस्य राक्षसा दानवस्य ये त्वं दृष्टा प्रलयायस्ते दे स्वाद्ये शान्तारं ध्रुवं यस्मिन् गेहे च कवचं
व्यामेवा यदि तिष्ठति त्वं देशस्तु परित्यज्य प्रयान्ति चाति दूरतः। इति श्री ब्रह्मा संहितायां त्रैलोक्यविजयं नाम श्रीनृसिंह कवचं सम्पूर्णम्।